येनाक्षर समाम नायं अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ चतुर्थोऽध्यायः प्रथमः पादः पार्ट् वन् ज्ञाप्रातिपदिकात् स्वौजसमौच्छष्टाभ्यां भिस्नेभ्यां भ्यस्नसिभ्यां भ्यस्नस् ओस् आं नि ओस् सुप् स्त्रियाम् अजाद्यतष्टाप् ऋन्नेभ्यो नीप् उगितश्च वनोरच पादोऽन्यतरस्यां टाब्रुचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः दाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणै द्वयसदध्नै मात्रच्तयप्ठै कै क्वरख्युनां ययश्च प्राचां ष्फस्तद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः अपरिमाणदिस्ताचितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेऽन्यतरस्यां बहुव्रीहेरूधसोमीष् सङ्ख्याव्ययादेर्नीप् दामहायनान्ताच्च अन उपधालोऽपिनोऽन्यतरस्यां नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरै च वृषाकप्यग्निकुसितकुसीदानामुदात्तः मनोरौ वा वर्णादनुदात्तात्तोपधात्तो नः अन्यतो ङीष् शिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबराद् वृत्यमत्रावपनाकृत्रिमाश्राणा स्थौल्यवर्णनाच्छादनायो विकारमैथुनेच्छा केशवेशेषु शोणात् प्राचां वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवन मातुलाचार्याणामानुक् क्रीतात् कर्णपूर्वात् तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च न क्रोडादिबह्वचः सह नैविद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्येप् एण्ड् आफ् पार्ट् वन्।